सत्कृतः सत्कृतिः साधु जह्नुन्नारायणो नरः असंक्रेयो प्रमेयात्मा विशिष्टाशिष्टकुच्यः तद्दाद्दसिद्धिसङ्कल्पः सिद्धिदसिद्धिसाधनः वृषाहि वृषभो विष्णु वृषपर्वो वृषोदरः वर्धमो वर्धमानश्च विविक्तश्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा सिपि विष्णुप्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः उद्गस्पष्टाक्षरी मन्त्रा चन्द्रांशु भास्करतिथिः अमृतांशुद्धो बीजं सतिबिन्दुस्य औषधं जगतस्येचु सत्यधर्मपरभूतभव्य भवन्नादो पवनपावनानः कामः कामकृत्कान्ता कामः कामप्रदप्रभुः युगादियुगावत्तो नैकमायो महासनः अदृश्यव्यक्तरूपस्य सहस्रजित् अनन्तजित् इष्टो विशिष्टशिष्टेष्टि शिखण्डी नैशो निशः क्रोधः क्रोधः कुत्ता क्रोधः अच्युतप्रयतप्राणो प्राणदो वासवानजः अपान्निरधिष्ठानम् अप्रमत्तितप्रतिष्ठतः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः देवो बृहद्भानु आदिदेवो पुरन्दरः अशोकस्तारणस्तारः सूरः आनुकूल पद्मी पद्मनिवीक्षणः पद्मनाभो रवीन्द्राक्ष पद्मगर्भशरीरबुद्ध महद्दी बुद्धो बुद्धात्मा महक्षो गरुडज्वलः अतुलसमयो भीमा समयज्ञो हरिहरि सर्वलक्ष्मण लक्ष्मण्यो लक्ष्मीवान् समितज्ञः विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानमितासनः उद्भवक्षोभणो देवा श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्गुः व्यवसायो व्यवस्थानो संस्थानो स्थानदोदरः परद्दी परमत्तुष्ट रामो विरामो विरजो मार्गो नैयो नयो नयः वीरशक्तिमतान् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राण प्राणदप्रणः प्रदुः प्रमाण